अङ्गारकस्तोत्रम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः रोगहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुज सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पकै सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः रोगहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुज सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पकै सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः रोगहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुज सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पकै सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः रोगहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुज सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः
ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः
कामदो धनहृत्कुज सामगान प्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः रुरहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुज सामगान प्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः रुरहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुज सामगान प्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरा सुतः कुमारो मंगलो भौमो महाकायो धनप्रदः रुरहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुज सामगान प्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामानेतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः यो चाये दहने भौमस्य मङ्गलं बहुपुष्पके सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्।
इति श्रीस्कन्दपुराणे श्री अङ्गारकस्तोत्रम्।